नमस्कार भक्त हो. आज आषाढी एकादशी निमित्त श्री विठू माऊलींची कृपा मिळवण्यासाठी आपण पांडुरंग मंत्राचे 108 वेळा श्रवण करणार आहोत. चला तर या व्हिडिओला सुरुवात करूया. श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम्. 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 श्रीवत्सं धारयन्
वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन्
वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम् श्रीवत्सं धारयन् वक्षे मुक्तामाला षडाक्षरम्